अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नमस्कारः। अहं डॉक्टर माधवेश्वर चौधरी कनिष्ठोपाध्याय कक्षायाः व्याकरणशिक्षणे स्वागतं व्याहरामि। वृद्धिसंज्ञा। वृद्धिसंज्ञा विधायक सूत्रम् अस्ति वृद्धिरादैच्। आदैच् वृद्धिसंज्ञः स्यात् इति सूत्रस्य वृत्तिः अस्ति। आत् ऐच् अर्थात सूत्रे आत् अस्ति। आत् मध्ये यः तकारः सः तकारः तपरस्तत्कालस्य सूत्रकारणात् अस्ति। अतः अत्र आकार कथनेन केवलं दीर्घ आकारस्य बोधः भवति। ह्रस्व अकारस्य प्लुत अकारस्य च बोधः तपर्कारणात् न भवति। अतः आत् अर्थात आ। ऐच् च ऐच् ऐच् प्रत्याहारः अस्ति। ऐच् प्रत्याहारे ऐ औ इति द्वौ वर्णौ स्तः। अतः आ ऐ औ एतेषां त्रयाणां वर्णानां वृद्धिसंज्ञा अनेन सूत्रेण भवति इति सूत्रार्थः लभ्यते। वृद्धिसन्धेः। वृद्धिसन्धि विधायक सूत्रम् अस्ति वृद्धिरेचि। एतस्य सूत्रस्य वृत्तिः अस्ति आदेचि परे वृद्धिरेकादेशः स्यात्। पदद्वयात्मकं सूत्रम् अस्ति। एकं पदम् अस्ति वृद्धिः, द्वितीयं पदम् अस्ति एचि। पंचम्यन्त आत् पदस्य आद्गुणः इति सूत्रात् अनुवृत्तिः आगच्छति। एकः पूर्वपरयोः इति सूत्रस्य अधिकारः अस्ति। अतः सूत्रस्य अर्थः भवति अवर्णात् परे एच् प्रत्याहारस्थ वर्णाः सन्ति तर्हि पूर्वपरयोः स्थाने एकः वृद्धि आदेशः भवति इति। गुणापवादः अर्थात यदि एकस्मिन् स्थाने गुणसन्धेः प्राप्तिः अस्ति तथा वृद्धिसन्धेः अपि प्राप्तिः अस्ति, तत्र वृद्धिसन्धिः भवति, गुणसन्धिः न भवति। उदाहरणेन पश्यामः वयम्। आद्गुणः इति सूत्रेण अवर्णात् परे अच् प्रत्याहारस्थ वर्णाः सन्ति तदा पूर्वपरयोः स्थाने गुणः एकादेशः भवति।
वृद्धिरेच इति सूत्रेण अवर्णात् एच प्रत्याहारस्थ वर्णानां परे पूर्वपरयोः स्थाने वृद्धिरेकादेशः भवति। अच प्रत्याहारस्थ वर्णानां परे गुणसंधि भवति, एच प्रत्याहारस्थ वर्णानां परे वृद्धि संधि भवति। अच प्रत्याहारे एव एच प्रत्याहारः आगच्छति। अतः वृद्धिरेचि सूत्रस्य यत्र प्राप्तिः भवति तत्र आद्गुणः इति सूत्रेण अर्थात एच प्रत्याहारस्थ वर्णानां परे आद्गुणः इति सूत्रेण गुणसंधि न भवति इति गुणापवादः वाक्यस्य आशयः इति। उपसर्गादृति धातो इदं सूत्रम अपि वृद्धि संधि विधायकं सूत्रम अस्ति। सूत्रस्य वृत्तिः अस्ति अवर्णान्तादुपसर्गाद्रिकारादौ धातौ परे वृद्धिरेकादेशः स्यात्। अर्थात अवर्णान्तात् उपसर्गात् परे यदि ऋकारादि धातुः अस्ति तर्हि पूर्वपरयोः स्थाने वृद्धिरेकादेशः भवति। अवर्णान्तः उपसर्गः पूर्वं स्यात् तथा परे ऋकारादि धातुः अस्ति तदा पूर्वपरयोः स्थाने वृद्धिरेकादेशः भवति। उदाहरणेन पश्यामः वयं कृष्ण एकत्वम् इत्यत्र णकारे अकारः अस्ति, एकत्वम् इत्यत्र एकारः अस्ति। वृद्धिरेच इति सूत्रेण अकार एकारयोः स्थाने वृद्धि ऐकारः भवति। तदा कृष्ण ऐकत्वं वर्ण संयोगः कृष्णैकत्वम् इति सिद्धम्। गंगा ओघः गा इत्यत्र आकारः अस्ति, ओघः इत्यत्र ओकारः अस्ति। द्वयोः वर्णयोः स्थाने वृद्धिरेच इति सूत्रेण वृद्धिरेकादेशः भवति। औ तदा गंग औ घः संयोगे गंगौघः इति सिद्धम्। उपरिच्छति पकारे अकारः अस्ति, रिच्छति इत्यत्र ऋकारः अस्ति। अत्र ध्यातव्यं यत् उपशब्दः उपसर्ग शब्दः अस्ति, अर्थात
अवर्णान्तः उपसर्गः अस्ति उप, पकारे अकारः अस्ति अतः अवर्णान्तः उपसर्गः अस्ति उप। ऋच्छति क्रियापदम् अस्ति। ऋच्छति क्रियापदस्य ऋकार परे उपसर्गात् धृति धातौ इति सूत्रेण अकार ऋकारयोः स्थाने वृद्धि भवति आ, तथा उरण रपरः इति सूत्रेण आकारे ऋकारः अस्ति इति कारणात् रपरः भवति आर्। तदा उप आर् छति संयोगे उपार्छति इति सिद्धम् इति। दीर्घ संधि। दीर्घ संधि विधायकम सूत्रम अस्ति अकः सवर्णे दीर्घः। अकः सवर्णे च परे पूर्वपरयोर् दीर्घ एकादेशः स्यात् इति सूत्रस्य वृत्तिः अस्ति। अचि पदस्य अनुवृत्तिः इको यणचि इति सूत्रात् आगच्छति। एकः पूर्वपरयोः इति सूत्रस्य अधिकारः अस्ति। अतः सूत्रस्यार्थः भवति अकः अर्थात अक प्रत्याहारस्थ वर्णानां परे सवर्ण अच प्रत्याहारस्थ वर्णाः स्युः तदा पूर्वपरयोः स्थाने दीर्घः एकादेशः भवति। अत्र उदाहरणेन पश्यामः वयं दैत्य अरिः यकारे अकारः अस्ति। अरिः इत्यत्र अकारः अस्ति। द्वयोः वर्णयोः स्थाने अकः सवर्णे दीर्घः इति सूत्रेण सवर्ण वर्ण कारणात् आकारः भवति। तदा दैत्य आ रेः संयोगे दैत्यारेः इति सिद्धम्। श्री ईशः। श्री मध्ये दीर्घ इकारः अस्ति। ईशः मध्ये अपि दीर्घ इकारः अस्ति। अकः सवर्णे दीर्घः इति सूत्रेण द्वयोः वर्णयोः स्थाने दीर्घ इकारः भवति। तदा श्र ई शः संयोगे श्रीशः इति सिद्धम्।
विष्णु उदयः इत्यत्र णकारे उकारः अस्ति, उदयः इत्यत्र उकारः अस्ति। द्वयोः वर्णयोः मध्ये सवर्णकारणात् अकः सवर्णे दीर्घः इति सूत्रेण दीर्घ उकारः भवति। तदा विष्णु उदयः संयोगे विष्णुदयः इति सिद्धम्। होत्री ऋकारः इत्यत्र होत्री मध्ये ऋकारः अस्ति, ऋकारः मध्ये अपि ऋकारः अस्ति। द्वयोः वर्णयोः मध्ये सवर्णकारणात् अकः सवर्णे दीर्घः इति सूत्रेण दीर्घ ऋकारः भवति। ऋ तदा होत् ऋकारः संयोगे होत्रीकारः इति सिद्धम् इति।